ब्रह्मण्यसहस्रनामं बहुदीपदिनोण्ड शत्रुघ्नाय नमः ॐ जिगिवागिनाय नमः ॐ श्रीमदे नमः य नमः ॐ शुशये नमः ॐ शुद्धाय नमः ॐ शाश्वय नमः चगराय नमः ॐ शरण्याय नमः ॐ सुभदाय नमः ॐ सामः शि ीष्टाय नमः ॐ शुभलक्षणाय नमः ॐ शन्दाय नमः ॐ शूलधाराय नमः ॐ शरी

श्रिगण्डमात्मजाय नमः ॐ चूराय नमः ॐ शान्दिय नमः ॐ शोनाशनाय नमः शाण्माधुराय नमः ॐ षण्मुखाय नमः ॐ शिस्ुनैश्वर्यसम्य उदाय नमः ॐ शिश्चक्रस्थाय नमः ॐ सवणुमि नाय नमः ॐ चरङ्गक्षुरीपरगाय नमः ॐ सावरगीताय नमः ॐ सगाय नमः ॐ सः शास्त्रशुधिपारगाय नमः ॐ षस्वर्गरूपाय नमः ॐ षष्टिरीवाय नमः ॐ शररिग्णाय नमः षडाक्षराय नमः ॐ षट्टिक्तदरसीमरे नमः ॐ षडादाराय नमः ॐ ॐिक्रमाय नमः ॐ षड्गोणम सत्यनिलयाय नमः ॐ चन्दयित्वपरिहारगाय नमः ॐ चीनाण्डये नमः ॐ जगद्भगाय नमः ॐ स्कन्दाय नमः सगचानन्दाय नमः ॐ साङ्गदये नमः ॐ सगत्परहिमन्याय नमः ॐ सगत्याच्यशुयाय नमः सर्वज्ञाय नमः ॐ सर्वदाय नमः ॐ सगद्गिणी नमः ॐ सगल्लभाय नमः ॐ चित् सिद्धिदाय नमः ॐ सौलम्बाय नमः ॐ सिद्धेशाय नमः ॐ सिद्धास्तनाय नमः ॐ सि दात्ताय नमः ॐ चित्तसंकल्पाय नमः ॐ चित्ताय नमः ॐ चादवे नमः रेश्वराय नमः ॐ शभुजाय नमः ॐ नमः ॐ साक्षै नमः ॐ सप् प्रसादाय नमः ॐ स्नादनाय नमः ॐ सदावदये नमः ॐ सवयं योजिदेशे नमः ॐ वयं बहुवे नमः ॐ सर्वदोमुगाय नमः ॐ समर्थाय नमः ॐ सकृदाय नमः ॐ शक्षमाय नमः ॐ शाघोषाय नमः ॐ शमोगाय नमः ॐ सगदाय नमः जहुले नमः ॐ सप्तसंन्याय नमः ॐ शरश्रेष्ठाय नमः ॐ शशीलाय नमः य सादगाय नमः ॐ चम्पाप्याय नमः